श्रीशैलपुत्री स्तोत्रम् ध्यानम् वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ श्रीशैलपुत्र्यै नमः। ध्यानं समर्पयामि। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं
शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं
शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं
शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी
मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान्
सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनीं शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं
धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् प्रथमदुर्गा त्वं हि भवसागरहतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्